अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहं सोममाहनसं बिभर्म्यहन्वष्टारमुतभूषणं फलम् अहं दधामित्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्री सङ्गमने वसूनाञ्चिकितुषे प्रथमा यज्ञियानाम् तां मा देवाव्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीम् मया सोमन्नमत्तियो विपश्यति यः प्राणिति यजीम् शृणोत्युक्तम् अमन्तवो मान्तौ पक्ष्यन्ति श्रुधिः श्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदम् वदामि जुष्टम् देवेभिरुतमानुषेभिः यम् गामयेतन्तमुग्रम् कृणोमि तम् ब्रह्माणन्तमृषिन्तम् सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवे